యొక్క గోత్రములు నామధేయము నక్షత్రము మీ కుటుంబంలోని సభ్యుల యొక్క నామధేయ నక్షత్రము మనసులో ఒకసారి సంకల్పం చేయండి సంకల్ప విధానం తెలిసిన వారు సంకల్పం చేయండి తెలియని వారు స్వామివారిని అమ్మవారిని ప్రార్థన చేయండి ఎల్లారూ ఉంగలోడియ గోత్రం నామధేయం నక్షత్రం కుటుంబத்தில் எல்லாரோடிய நாமதேய நட்சத்திரம் மனசுல ஒருவாட்டி சங்கல்பம் பண்ணுங்கோ சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பம் பண்ணுங்கோ சங்கல்ப விதானம் தெரியாதவா தாயாரியும் பெருமாளியும் பிரார்த்தனை பண்ணுங்கோ சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜய வீரிய அபய ஆயுராரோக்ய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் धर्मार्थ काम्यमोक्ष चतुर्विद फलपुरुषार्थ सिद्ध्यर्थम मनोवांचता फलसिद्ध्यर्थम राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्रशरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सव आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु गोविंदा। ओम श्री पद्मावत्ये नमः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शंखचक्र गदा हस्ते महालक्ष्मी नमोस्तुते। भक्तर्गले अंद महालक्ष्मी अंसमान श्री पद्मावती एनुम अललमेल मंगा तायारुकु अवलदु मनालरान श्रीनिवास पेरुमालोडु नडैपेरुम तिरुकल्याण उत्सवम इदु। इदे दरिसित्तु आदि दंपतिगलिन तिरुवरुवल पेरुवदर्कु अनैवरैयुम भक्तियुडन वरवेर्किरेन। முதலில் சங்கல்பத்தை சேவித்தோம், அதன்பின் விஸ்வக்சேனனின் ஆராதனை மற்றும் புண்ணியாக வாசனத்தை சேவிக்க இருக்கிறோம். தாயார் அலர்மேலும் அங்கை என்றும் வணங்கப்படுகிறார். கிழக்கு நோக்கி அமர்ந்து திருக்கோலம் கொண்டு அருட்காட்சி அமர்ந்து அருட்காட்சி அளிக்கிறாள். தலர் தீர்த்தம் பத்ம சரோவர் ஆகும். பஞ்சமி தீர்த்தம் என்னும் விழா இத்தீர்த்தத்தில் விசேஷமாக கொண்டாடப்படுகிறது. தினமும் இரவில் திருமலையில் இருந்து திருவேங்கடவன் இறங்கி வந்து அலர்மேல் மங்கை தாயாருடன் ஏகாந்தமாக இருந்துவிட்டு பின் விடிவதற்குள் திருமலைக்கு செல்வதாகவும் ஐதீகம். பக்தர்களுக்கு சுகங்களை வாரி வாரி வழங்குவதால் திருச்சனூர் சுகபுரி எனப்படுகிறது. பத்து ஆழ்வார்கள் மங்கள சாசனம் செய்த சிறப்புடையவள் அலர்மேல் மங்கை தாயார். திருமலையில் ஸ்வஸ்திவசனம் எனும் சம்ஸ்கிருத வரவேற்பை தினமும் வேங்கடவனுக்கு சமர்ப்பிக்கிறார்கள். அதில் உன்னுடன் அந்தர்யாமியாக உள்ள அலர்மேல் மங்கைக்கும் நல்வரவு என்று ஒரு சொற்தொடரும் உண்டாம். திருமலை நாயகனோடு ஒன்றிய நிலையில் அலர்மேல் மங்கை இருக்கிறாள் என்பது இதனால் தெளிவாகிறது. அலர்மேல் மங்கையின் தங்கத்தேர் வெள்ளித்தேர் திருவிழா மிகவும் பிரசித்தி பெற்றது. வரம் தரவே வந்திட மகாலட்சுமி தாயே, அன்போடு அழைக்கிறோம் எம் இல்லம் வருக. சிரம் தாழ்த்தி பணிந்திட்டோம் ஸ்ரீ தேவியே வருக. கரம் சேர்த்து கும்பிட்டோம் கமல மகளே வருக. தாயாரை எம் பெருமானுக்கு புருஷக்காரி என்பார்கள். இந்த புருஷக்காரி என்பதின் பொருள் என்னவென்றால், புருஷனாக நடந்து கொள்ளாதவர்களை திருத்தி புருஷனாக்குவதே ஆகுமாம். ஒரு புருஷனாகப்பட்டவர் உயர்ந்த லட்சியத்தை நோக்கி தைரியமாக முன்னே செல்ல வேண்டும். ஆனால் ஒரு ஜீவாத்மா எம் பெருமானை பக்தியுடன் அணுக முடியாதபடி அவனது பாபங்களை அவனை தடுக்கின்றனாம். பிராட்டி பெற்ற தாயைப் போல் தன்னுடைய உபதேசங்களாலும் அன்பினாலும் அவனை திருத்தி அவனது பாபங்களை தனது திருவருளால் போக்கி எம்பெருமானை நெருங்க வைக்கிறாளாம். அதாவது ஜீவாத்மா என்கிற புருஷனை உண்மையான புருஷனாக நல்ல தன்மையுடையவனாக ஆக்கிறபடியால் தாயார் புருஷக்காரி என்கிறார்கள். லக்ஷ்மி புருஷக்காரத்வே
பரமரிஷபி என்கிறது சாஸ்திரம். இவ்வாறாக பக்தர்களும் எம் பெருமானுக்கு குமிடையே ஒரு பாலமாக செயல்படுகிறார் அந்த தாயார் ஸ்ரீ பத்மாவதி. இந்த உபகாரத்தை தான் ஸ்ரீ பத்மாவதி தாயார் திருச்சானூரிலிருந்து வருகின்ற பக்தர்களை முதலில் திருச்சானூர் சென்று தாயை தரிசித்து விட்ட பின்பு திருமலை ஏறி என்னிடம் வாருங்கள் என்றாராம். உங்களுக்கு பரிபூர்ண பலன் கிட்டும் என்றும் திருவாய் மலர்ந்தறியுள்ன்றாராம். இது அந்த ஆதி தம்பதிகளுக்கிடையே பக்தர்களுக்கு திருவருள் புரிகின்ற விஷயத்தில் ஏற்பட்ட ஒரு உடன்படிக்கை என்றும் கூட சொல்லலாம். பக்தர்களே, இந்த கலியுகத்திலே பாப்பங்களுக்கு குறைவே இல்லை. நம்மிடம் இருப்பது ஒரு பாப்ப மூட்டை. இந்த மூட்டையை சுமந்து கொண்டு மலையேறும் சிரமத்தை கூட பக்தர்களுக்கு வைக்காமல் முதலில் அடிவாரத்தில் இருக்கும் திருச்சானூர் திவ்ய க்ஷேத்திரத்திற்கு சென்று ஸ்ரீ பத்மாவதி தாயாரை தரிசித்து பிரார்த்தித்து கொண்டு அந்த பாப்ப மூட்டையை இறக்கி வைத்துவிட்டு தாயாரின் திருவருள் பரிசுத்தமாகி போய பிழையும் புகுத்தருவான், நின்றனவும் தீயினால் தூசாகும் என்று ஸ்ரீ ஆண்டாள் பிராட்டி அருளியிருப்பது போல தூய்மையான மனதோடு திருமலை ஏறி திருவெங்கடத்து எம்பெருமானை சேவித்து வேண்டிய வரங்களை பெறுவது எளிதல்லவா? இந்த உபகாரத்தை தான் தாயாரும் எம்பெருமானும் தனித்தனி अश्विनो वै देवानां विरजोगाभ्याम् एव अस्मै भेषजम् करोति पञ्च उपेति दधाति पान्तः यज्ञः यावान् एव यज्ञः तस्मै भेषजम् करोति ऋतव्याः उपेति दधाति ऋतूनां कृत्यैः पञ्च उपेति दधाति पञ्च वै ऋतवः यावन्तः एव ऋतवः तान् कल्पयति समानप्रभृतय इति समाना प्रभृतयः भवन्ति तस्मात् समानो इति समान उदर्काः तस्माद् समानाः ऋतवः एकेन पदेन व्यावर्तन्त इति वि आवर्तन्ते तस्माद् ऋतवः व्यावर्तन्त इति वि आवर्तन्ते प्राणभृत इति प्राणभृतः उपेति दधाति रेतसि एव प्राणानिति प्राणान् दधाति तस्माद् समानाः सन्तः ऋतवः न जीयन्ते अथो इति वेति जनयति एव येन एषः वै वायुः यत् प्राण इति प्राणः यत् ऋतव्याः उपधायेत्युपाधाय प्राणभृत इति प्राणभृतः उपदधातीत्युपादधाति सर्वान् ऋतून् अन्विति वायुः एति वरीवर्ति वृष्टिसनेति वृष्टि शनेः उपेति दधाति वृष्टिः एव अवेति रुन्धे यत्कथेत्यकथा ध्यादित्युपादध्यात् एकं ऋतं वर्षेत् अनुपति
పరిహారమిత్యను పరిహారము సాధయతిజతే ప్రాణపత ఇది ప్రాణపత ఉపధాయేత్యుపాధాయ వృట్టి సనిరితి వృట్టి సనే ఉపధాతిస్మాదే వాయు ప్రచ్యుతేతి వాయో ప్రచ్యుదివ వృట్టి ప్రసవ వై వయస్ నానా మనసై నానా మనస ఖలు వై ప్రసవ్రత ఇది నానా వ్రతే అవ అభీతి సమనస ఇవ్వం కామయేదాపశుతి వయస్ అపశ్యా ఉపేతి దధ్యాత్ అసం జ్ఞానమిత్యసం జ్ఞానం ఉపధాయేత్యుపాధాయ్యాహేది జ్ఞానం అస్మై పశుభిరితి పశుభి కరోతి పశువానితి పశుమాన చతస్ర పురస్వేది దాతి తస్మాత్ చరి చక్షుషాణి ద్వైతి కృష్ణేది మూర్ధన్వతిరితి మూర్ధన్వతి భవంతి తస్మాత్ మూర్ధ పంచ దక్షిణాయ శ్రోణ్యాపేది దాతి పంచ ఉత్తరస్యామిత్యుత్తరస్యాం తస్మాత్ పశ్చాత్ వర్షీయాది పురస్తాద్ ప్రవణ ఇది పురస్తాద్ ప్రవణ వసో వస్తః వయ ఇది దక్షిణే అగుంసే ఉపేతి దాతి ప్రశ్నే వయ ఇది ఉత్తర ఇత్యుత్తరే అగుంసో ఏవ ప్రతీతి దాతి వ్యాఘ్ర వయ ఇది దక్షిణే పక్షే ఉపేతి దాతి సింహావయ ఇది ఉత్తర ఇచ్యుత్ పక్షయో ఏవ వీర్యం దాతి పురుషావయ ఇది మధ్యే తస్మాత్ పశూనా అధిపతిరిత్యధిపతి ఇంద్రాగ్ని ఇదింద్ర అవ్యధమానాం ఇది స్వయమాతృణ్ణాం ఇది స్వయం ఆదృణ్ణేది దాతీంద్రాగ్నిభ్యామిదీంద్రాగ్నిభ్యాం వైమౌ లోకౌ విధృత విధృతౌ అనయో లోకయో విధృత్య ఇది అధృత ఇవ వై ఏషాది అంతరిక్షం ఇవ వై ఏషాగ్ని ఇదీంద్ర అగ్ని ఇది ఆహాంద్రాగ్ని ఇంద్ర వై దేవానాశోభృత విత్యోజసాయమంతరిక్షే చనుతే ధృత్యై స్వయమాదృణ్ణామితి స్వయం ఆదృణ్ణాం ఉపేతి దాతి అంతరిక్షం వై స్వయమాదృణ్యేతి స్వయం ఆదృణ అంతరిక్షం ఉపేతి ధత్తే అశ్వను ఉపేతి ఘాపయతి ప్రాణమితి ప్రాణం ఏవాస్యాహం దాతి అథో ఇది ప్రజాపత్యః వై అశ్వః ప్రజాపతినేతి ప్రజాపతినః ఏవ అగ్నే చినుదే స్వయమాదృణ్యేతి స్వయం ఆదృణ్ణా భవతి ప్రాణానామితి ప్రాణానామోత్సృజ్య ఇత్యుత్ అథో ఇది సువర్గస్యేతి సువాహకస్య లోకస్య అనుఖ్యాత్య ఇత్యనుఖ్యాత్యై దేవానాం వై సువర్గమితి సువాహకం లోకం యథాదిశాసమితి అవలీయంతే ఏతాః దిశ్యాః అవశ్యన్యతాః ఉవేతి అదధతాభిః వై దిశాగం హన్న దిశ్యాహ
दिशाम धृत्यादिवे धृत्ये दशा प्राणभृगैः प्राणभृगः पुरस्तात् उपेति दधाति न वा वै पुरुषे प्राणा इति प्राणाहानाभिः दशमे प्राणामिति प्राणानेव पुरस्तात् धत्तेः दत्तात् पुरस्तात् प्राणा इति प्राणाः इति पुट्ठवामित्युत गवाम् उपेति दधाति तस्मात् प्राणानामिति प्राणानाम् वाग् ज्योतिः उत्तमेत्युत तमादशा उपेति दधाति दशा हरेति दशा अक्षरा विराडिति वीराट् विराडिति वीराट् छन्दसा ज्योतिः ज्योतिः एव पुरस्तात् धत्ते तस्मात् पुरस्तात् ज्योतिः उपेति छन्दागं से पदुषो अजयम् अयोतान् बृहती अजयते तस्माद् बारहताः पशवः उच्यन्ते मा छन्दः इति दक्षिणतः उवेति दधाति तस्माद् दक्षिणावृत इति दक्षिणा आवृतः मासाः पृथिवी छन्दः इति पश्चात् प्रतिष्ठित्या इति प्रदेशित्यये अग्निः देवता इति उत्तरत इत्युत ओजः वै अग्निः ओजः एव उत्तरत इत्युत दरदः धत्तेः तस्मात् उत्तरतो विप्रजायेत्युत्तरतः जयति षट्त्रिगं सदिति षट् त्रिगं सदे समिति पद्यन्ते षत्रिगं सदक्षरे षत्रिगं सद् अक्षराः बृहति बारहदाः पशवः बृहत्या एव अस्मै पशो न अवेति रुन्धे बृहति छन्दसा लक्ष्याः पुरस्तात् उपेति दधाति सप्त पश्चात् सप्त वै शीर्षण्याः प्राणा इति प्राणाः द्वौ अवाचौ प्राणानामिति प्राणानाम् सवीर्यतायेति सवीर्या त्वाय मूर्धा असीराट् इति पुरस्तात् उपेति असुराः सर्वदाने देवाः येताः अक्ष्णया सौमीया इत्यक्ष्णया सौमीयाः अवश्यन्यताः अन्यथा नो चेत्यनो उच्च अन्यथा उवेति अदधत तत् असुराः न अङ्गायनित्यनो अवायन् ददः एवाः अभवन् परेति असुराः यत् अक्षया सोमीया इत्यक्षया सोमीयाः अन्यथा अनोच्चेत्यनो उच्च अन्यथा दधातिपदधाति भ्रातुया विभोत्याभ्रातुया भवति आत्मना परेति अस्य भ्रातृव्यः भवति आसुः सुहृदि प्रेमते इति पुरस्तात् वेति दधाति यज्ञमुखमिति यज्ञमुखं वै प्रवर्तते प्रेमते यज्ञमुखमिति यज्ञमुखम् एव पुरस्ताः देवीति यातयति सप्तादशः इति दक्षिणतः अन्नम् वै व्योमे दिवि ओमा अन्नम् सप्तदश इति सप्तादशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते अरुणः एकविगंस इत्येकविगंसः पश्चात् प्रतिष्ठेति प्रदेश
सा वै एकविकंसैत्येकविकंस प्रतिष्ठित्यादि प्रतिषिद्धये अन्तः पञ्चदश इति पञ्चदशः इति उत्तरत इत्युत्तरतः वोजः वै भान्तः वोजः पञ्चदश इति पञ्चदशः वोजः एव उत्तरत इत्युत्तरतः धत्ते तस्मात् ुत्तरदः अभिप्रयायीते प्रदो अष्टादश इत्यष्टादशः इति पुरस्ताद् वेति दधाति द्वौ त्रिवृता विदि त्रिमृतौ अभिपूर्वमित्यभिपूर्वम् यज्ञमुख इति यज्ञमुखे वीति गातयति अभिवर्त इत्यभिवर्तः स विगुंस इति सा विगुंसः इति दक्षिणतः वै अभिवर्त इत्यभिवर्तः अन्नम् स विगुंस इति सा अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अर्जते वत्सः द्वाविगुंसः इति पश्चात् यत् विगुंसतिः द्वे इति तेन विराजा विधिविराजौ यत् द्वे इति प्रतिष्ठेति प्रतिष्ठा तेन विराजा विधिविराजौ विराजो रिति विराजो ओहो एव अभिपूर्वमित्यभिपूर्व अन्नाद्यैत्यन्ना अद्ये प्रदिति तिष्ठति तपः नवदश इति नवदशः इति उत्तरद इत्युत्तरतः तस्मात् सव्यः हस्तयोः तपस्वीर इति तपस्वीरः योनिः चतुर्विगुंस इति विगुंसः इति पुरस्ताद् उपेति दधाति चतुर्विगुंसत्यक्षरेति चतुर्विगुंसति अक्षराः गायत्री गायत्री यज्ञमुखमिति यज्ञमुखम् यज्ञमुखमिति यज्ञमुखम् एव पुरस्तादेवीति यातयति गर्भाः पञ्चविगुंस इति पञ्चविगुंसः इति दक्षिणतः अन्नम् वै गर्भाः अन्नम् पञ्चविगुंस इति पञ्चविगुंसः अन्नम् एव दक्षिणतः तस्मात् दक्षिणेन अन्नम् अद्यते वोजः तृणव इति त्रिनवः इति पश्चात् इमे वै लोकाः तृणव इति त्रिनवः येषु एव लोकेषु प्रदिति संहरण इति संहरणः त्रयो विगुंस इति त्रयः विगुंसः इति उत्तरद इत्युत्तरतः तस्मात् सव्यः हस्तयोः सम्भाट्यतर इति सम्भाट्य क्रतुः एकत्रिगुंस इत्येकत्रिगुंसः इति पुरस्तात् वेति दधाति वाक् वै क्रतुः यज्ञमुखमिति वाक् यज्ञमुखमिति यज्ञमुखम् एव पुरस्तादेवीति यातयति ब्रह्मस्य विष्टपम् चतुस्त्रिगुंस इति चतुः त्रिगुंसः इति दक्षिणतः असौ वै आदित्यः ब्रह्मस्य विष्टपम् ब्रह्मवर्चसमिति ब्रह्मवर्चस एव दक्षिणतः धत्ते तस्मात् दक्षिणः अर्धः ब्रह्मवर्चसि धर इति ब्रह्मवर्चसि रः प्रतिष्ठेति प्रतिष्ठात्रयस्त्रिगुंस इति त्रयः त्रिगुंसः इति पश्चात् प्रतिष्ठित्या इति प्रतिष्ठित्यै नाकः षट्त्रिगुंस इति षट् त्रिगुंसः इति उत्तरत इत्युत्तरतः सुवर्ग इति सुवहागः वै लोकः नाकः सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्या इति समष्ट्यै नमः लक्ष्मीनाथ समारंभां नाथ यामुन मध्यमां अस्मत् आचार्य पर्यंतां वंदे गुरुं परंपरां भक्तर्गले इंद पांचरात्रम आगमं पड़ि मुदलिन संकल्पं மற்றும் விஸ்வக்சேனனின் ஆராதனை சுத்தி புண்ணியாக வாசனம் ரக்ஷாபந்தனம் கைங்கரியத்தை சேவித்தோம். அடுத்தது இந்த திருமணத்தில் முக்கியமான ஒரு கட்டம் கன்னியாதானம். அந்த
தாயார் அந்த எம்பெருமானை கரம் பிடிப்பதற்காக அந்த தங்க சிம்மாசனத்தில் காத்து கொண்டு இருக்கிறாள். காலம் பல நகர்ந்தது. ஒரு சமயம் பூ உலகில் சௌராஷ்டிரா தேசத்தை பத்ரசிரவன் என்ற மன்னன் ஆண்டு கொண்டு இருந்தான். அவனுக்கு சுசந்திரிகா என்ற மனைவியும் சாருமதி என்ற மகளும் இருந்தனர். திருமால் மீது திருமகள் மேலும் அளவற்ற பக்தி கொண்டிருந்தார்கள். மன்னனும் அரசியும் இளவரசியும் அப்படியே இருந்தால் தன் மீது மாறாத பக்தி கொண்ட அவர்களின் மூலமே மகாலட்சுமி பூஜையை பூவிலகிற்கு அளித்திட தீர்மானித்தாள் அந்த அலைமகள். எனவே சுக்லபட்சத்து வெள்ளிக்கிழமை தினம் ஒன்றில் வயதான பெண்மணியாக உருமாறி மன்னனின் அரண்மனைக்கு வந்து அரசியை சந்திக்கச் சென்றாள். அந்த சமயத்தில் அரசி சுதந்திரிக்கா வயிறு நிறைய விருந்துணைவை உணவிட்டு தாம்பூலம் தரித்து கொண்டு ஓய்வாக படுக்கையில் சாய்ந்திருந்தாள். அவளை பார்த்த அலைமகள், இன்றைய தினம் நீ வணங்கும் திருமகளுக்கு மிகவும் உயர்ந்த நாளாயிற்று. இன்று விரதம் இருந்து அவளை வணங்காமல் இப்படி உண்டுவிட்டு ஓய்வெடுத்துக் கொண்டிருக்கிறாயே என்று கேட்டாளாம். इन्द्रः वोजः विष्णुः वोजः क्षत्रं वोजः पञ्चदश इति पञ्चदशः वोजः एव उत्तरदैत्यतो तस्मात् उत्तरदोऽभिप्रयायि च्युत्तरतः अभिप्रयायि जयति वसूनां भागः असि इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञमुखं वै वसवः यज्ञमुखमिति यज्ञमुखम् रुद्राः यज्ञमुखमिति यज्ञमुखम् चतुर्विगुंस इति चतुः विगुंसः यज्ञमुखमिति यज्ञमुखम् एव पुरस्ताः देवीति यातयति आदित्यानां भागः असि इति दक्षिणतः अन्नम् वै आदित्याः अन्नम् मरुतः अन्नम् गर्भाः अन्नम् पञ्च विगुंस इति पञ्च विगुंसः अन्नम् एव दक्षिणतः तस्मादे दक्षिणेनान्नम् अज्यते अदित्यै भागः असि इति पश्चादे प्रतिष्ठेति प्रतिष्ठा वै अदितिः प्रतिष्ठेति प्रतिष्ठा त्रिणवा प्रतिष्ठेति प्रतिष्ठा त्रिणवैति त्रिणवः प्रतिष्ठित्या इति प्रतिष्ठित्येवस्य सवितुः भागः असि इति उत्तरदैत्युतरतः ब्रह्मा वै देवः सविता ब्रह्म ब्रह्मा चतुष्टो मयि चतुः सोमः ब्रह्मवक्षसमिति ब्रह्म वक्षसम् एव उत्तरदैत्युदरतः धत्ते तस्मात् उत्तर इत्युदरः अर्धः ब्रह्मवक्षसिधर इति ब्रह्मवक्षसीधरः सावित्रवतीति सावित्रावती भवति प्रसूच्या इति प्रसूच्यै तस्मात् ब्राह्मणानाम् शनिः प्रसूतेति प्रसूता धर्त्रः चतुष्टोमैति चतुः स्तोमः इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञमुखं वै धर्त्रः यज्ञमुखमिति यज्ञमुखं चतुष्टोमैति चतुः स्तोमः यज्ञमुखमिति यज्ञमुखम्
पुरस्ता देवीति यातयति यावाना भागः असि इति दक्षिणतः मासाः वै यावाः अर्धमासा इत्यर्थ मासाः अयावाः तस्मात् दक्षिणावृत इति दक्षिणा आवृतः मासाः अन्नं वै यावाः अन्नं प्रजा इति प्रजाः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यतेर्भूणा भागः असि इति पश्चात् प्रतिष्ठित्या इति प्रतिष्ठित्यै विवर्त इति विवर्तः अष्टाचत्वारिकंस इत्यष्टाचत्वारिकंसः इति उत्तरद इत्युत्तरतः अनयोः लोकयोः सवीर्यत्वायेति सवीर्य स्मात् इमौ लोकौ समावत्वीर्यामिति समावत् यस्य मुख्यवतीरिति मुख्यावतीः पुरस्तात् उपधीयन्त इत्युपधीयन्ते मुख्यः एव भवति इति अस्य मुख्यः जायते यस्य अन्नवतीरित्यन्नावतीः दक्षिणतः अत्ति अन्नम् येति अस्य अन्नाद इत्यन्नादः जायते प्रतिष्ठावतीरिति प्रतिष्ठावतीः पश्चात् प्रतीति एव तिष्ठति यस्य ओजस्वतीः उत्तरद इत्युत्तरतः ओजस्वी एव भवति इति अस्य ओजस्वी जायते अर्कः वै एषः यद् अग्निः तस्य एतत् एव स्तोत्रम् एतत् शस्त्रं यत् एषा विधेति विधा विधीयत इति विधीयते अर्के एव तत् अर्क्यम् अनु विधीयते अत्ति अन्नम् एति अस्य इत्यन्न अधः जायते यस्य एषा विधेति विधा विधीयत इति विधीयते यः उच्चेन एवं वेद सृष्टिः उपेति दधाति यथा सृष्टमिति यथा सृष्टम् एव अवेति रुन्धेन वै इदं दिवा नक्तम् आसीत् अव्यावृत्तमित्यवृत्तम् ते देवाः एताः व्युष्टिरिधिवि उष्टिः अपश्यन्नेताः उपेति अदधत ततः वै इदं वीति औच्छत् यस्य एताः उपधीयन्त इत्युपधीयन्ते वीति एव अस्मै उच्छति अथो इति तमः एव अपेति हते अग्ने जातान् प्रेति नुदानः सपत्नान् इति पुरस्तात् उपेति दधाति जातान् एव भ्रातृव्यान् प्रेति नुदते सहसा जातान् इति पश्चात् जनिष्यमानान् एव प्रतीति नुदते चतुश्चत्वारिकंस इति चतुः चत्वारिकंसः सोमः इति दक्षिणतः ब्रह्मवर्चसमिति ब्रह्मवर्चस वै चतुश्चत्वारिकंस इति चतुः चत्वारिकंसः ब्रह्मवर्चसमिति ब्रह्मवर्चस एव दक्षिणतः धत्ते तस्मात् दक्षिणः अर्धः ब्रह्मवर्च वर्चसिधर इति ब्रह्मवर्चसि षोडशः स्तोमः इति उत्तरत इत्युदुतरतः ओज वै षोडशः ओजः एव उत्तरत इत्युदुतरतः धत्ते तस्मात् उत्तरदोऽभिप्रजाति उत्तरतः जयति वज्रः वै चतुश्चत्वारिकंस इति चतुः चत्वारिकंसः वज्रः षोडशः यत् एते इति इष्टके इति उपदधाति इत्युपदधाति जातान् च एव जनिष्यमानान् च भ्रातृव्यान् धनुद्येति प्राणुद्या वज्रम् अनुप्रेति हरति श्रुत्यैरीशवतीमिति पुरीशावतिः मध्ये उपेति दधाति पुरीश वै मध्यम् आत्मनः सात्मानमिति सा आत्मानम् एव अग्निम् शृणुते सात्मा अमुस्मिन् लोके भवति यः एव
ऋग्वेदा वै असपत्ना नाम इष्टका येता उपधीयुप धीये नस्पत्ति पशु वै यद अग्नि विराज इति विराज सिद्ध्यामेदी दधाति विराजमिति विराजम् उत्तमामित्युतो तमाम् पशुषु दधाति तस्माद् पशुवानिति पशुमान् उत्तमामित्युतो तमाम् वाचम् वदति दशा दशेति दशा दशा उभेति दधाति सवीर्यात्वाया अक्ष्णया उभेति दधाति तस्माद् अक्ष्णया पशवः अङ्गानि प्रेति हरन्ति प्रतिष्ठित्या इति प्रतिष्ठित्यै यानि वै छन्दागं सुवर्ग्यानीति सुवः आसन्ने दैः देवाः सुवर्गमिति सुवागम् लोकम् आयन्ने ते नारषयः अश्राम्यन्ने ते तपः दानि तपसा अपश्यन्ने तेभ्यः एताः इष्टकाः निरति अनिमत एव छन्दः वरिवः छन्दः इति ताः उपेति अदधता ताभिः वै ते सुवर्गमिति सुवागम् लोकम् आयन्ने यते एताः ष्टकाः प्रदधातीत्युप दधाति यानि एव तैः एव यजमानः सुवर्गमिति सुवाहकम् लोकम् येति यज्ञेन वै प्रजापतिरिति प्रजापतिः प्रजा इति प्रजाः असृजदाता सोमभागैरिति स्तोमभागैः एव असृजदा यत् भागाः प्रदधातीत्युपदधाति प्रजा इति प्राजाः एव तत् यजमानः सृजते बृहस्पतिः वै एतद् यज्ञस्य तेजः समिति यत् सोमभागा इति सोमभागाः यत् सोमभागा इति सोमभागाः प्रदधातीत्युपदधाति तेजसमेव अग्निं चिनुते बृहस्पतिः वै एताम् यज्ञस्य प्रतिष्ठामिति प्रतिष्ठाम् अवश्यते यत् सोमभागा इति सोमभागाः यत् सोमभागाः मध्ये भनश्चमान कल्याणः Ah!
అవధరించగదయ్య అన్ని రసములు నీవు దివురుచున వెనిరే తేనెమో విరసము అవధరించగదయ్య అన్ని రసములు నీవు దివురుచున వెనిరే తేనెమో విరసము చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీర రసము చెలియ చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీర రసము కలయురతి కాంక్షలను కరుణారసము కలయురతి కాంక్షలను కరుణారసము అలరుమై పులకలను అద్భుత రసము అవధరించగదయ్య అన్ని రసములు నీవు తివురుచున వెనిరే తేనెమో విరసము సరసములను తగు హాస్య రసము పరుషం పువిరహాన భయరసంబు తరుణి సరసములను తగు హాస్య రసము పరుషం పువిరహాన భయరసంబు బెరయు నిబ్బరములను బీభత్సరసము గరిమ మరుయుద్ధాన ఘనరౌద్రరసము అవధరించగదయ్య అన్ని రసములు నీవు దివురుచున వెనిరే తేనెమో విరసము శాంతరసము నను పుమంతనములను నవరసములు వనిత ఆనందముల వడి శాంతరసము నను పుమంతనములను నవరసములు ఎనలేని శ్రీ వెంకటేశానితో కూడి ఎనలేని శ్రీ వెంకటేశానితో కూడి దినదిన వినోదాల తీరా
रसमो दिनरिन विनोदाल हिरमाय रसमो అవతరించగదయ్య అన్ని రసములు నీవు దివరుచునవే आदित्यम् असृजता प्रेतरिति प्रायति धर्मम् अन्वितिरिचनो इति दिवम् सन्धिरिति सन्धिः इति अन्तरिक्षम् प्रतिरिति प्रतिः इति पृथिवीम् विष्टम्भ इति विष्टम्भः इति वृष्टिम् प्रवेति प्रावा इति अहः अन्वेत्यनो वा इति रात्रिम् उशिके इति वसूने प्रकेत इति रागेतः इति रुद्राणे सुदीतिरिति सुदीतिः इति आदित्याने ओजः इति पृणे तन्तुः इति प्रजा इति प्राजाः पृतनाशाट् इति वसूने रेवत् इति ओढधीः अभिदित्यभेदित असियुक्त ग्रामेति युक्ता इन्द्रायात्वा इन्द्रम् जिन्वा इति एव दक्षिणतः वज्रम् वरीति अरुहते अभिजित्या इत्यभि चिच्चैताः प्रजा इति प्राजाः वप्राणा इत्यपाणाः असृजता दासो अधिपतिरित्यधिपतिः असि इति एव प्राणमिति प्राणम् अददात् यन्ता इति अपानमित्यपानम् च
नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा महादेवी च विद्महे विष्णुवत्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। सतुल
शं ननाथो ननाथ सदा वेंकटेशं स्मरामि स्मरामि हरे वेंकटेश प्रसीद प्रसीद प्रियं वेंकटेश प्रयच्छ